सनः परुषतति दुर्गानि विश्वः क्षामद्देवो अतिदुरितात्यग्निः पत्नोऽसि कमेड्योध्वरे स्तनाश्च होतानव्यस्ति स्वाञ्चाग्ने तनवं विप्रयस्व स्मभ्यञ्च सौभगमाजस्व भोवेद्युष्टमयिषो निषित्तं तवेन्द्रविष्णो रनुसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवीं लोक इहमादयन्तां कात्यायनाय विद्महे कन्या कुमारी धीमहि तन्नो दुर्गी प्रचोदयात् तच्छंयोरावृणीमहे गातुं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्च गातु भेषजं शन्नो अस्तु द्विपदे शञ्चुदुष्पदे ओं शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सबुंश्वतोर्त्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यश्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोज्जायागुश्च पूरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धुदयत्पुरुषः पादोस्यः बभात् पुनः ततो विश्वं व्यक्रामतु शासनान् शने अभि तस्माद्विराडजायत विराजो अधिपूरुषः सजातोऽत्यर्ष्यत पश्चाद्भूमिधोभ्रः तत्पुरुषेण विशा देवा यज्ञमतन्वत वसन्तोऽस्यासीराज्यं ग्रीष्मजिद्मशरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमितः कृताः देवा यज्ञं तन्वानाः अभद्रं पुरुषं पशुं तञ्यज्ञं परेषु प्रोक्षन्नो पुरुषं जातमगतः तेन देवाय चिन्ता साध्यार्चयष्टये तस्माद्यज्ञाः सर्वौतः रजस्सामानि जग्निरे छन्दागुं जग्निरे तस्मात् यतोत्तस्माजायत तस्मादस्वाजायन्त एके चोभयादतः गावो अजग्निरे तस्माज्जाता जावयः यत्पुरुषं विदधुः कतिदाव्यकल्पयन्नु मुखं किमस्य कौ बाहू कावूरूपादावुच्छेते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः ऊरूदस्य यद्वैश्यः पदव्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शेष्णोर्द्यौ समवर्तत पतिभ्यां भूमिस्त्रोत्रात् तदा लोकागुम्मकल्पयन्नु वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृते भवति नान्यः पन्दा विद्यते जनाय प्रजापतिश्चर्ति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति भेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्तैवं ब्राह्मणो विद्यात् तस्य देवासनुवसे ईर्षते लक्ष्मीश्च पत्युः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनोः व्याप्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना तच्छंयोरावृणीमहे गातुं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्च गातु भेषजं शन्नो अस्तु द्विपदे शञ्चुदुष्पदे ओं शान्तिः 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 हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यामृण्यं विन्देजं गामश्वं पुरुषानहम् अश्वपूर्वामृतमद्याम् अस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी दुषदां कांसोस्फुतामृण्यप्राकार मार्द्राञ्जलिं तेन तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिवोपक्वये श्रियं चन्द्रां प्रभासां यशसाज्वलन्तीं श्रीं लोके देवी दुष्टामुधारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वानुने आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च
वाक्षालक्ष्मीः उपैतु मां देव सकः कीर्तिश्चमनिनासः प्रादुर्भूतोऽस्पृराष्टेऽस्मिन् कीर्तिमूर्तिं ददातु मे क्षिप्तिपासामलाञ्ज्येष्ठां मलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाग्निन्नुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीषिणे ईश्वरीगुं सर्वभूतानां तामिवोपक्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मजिश्रेषयतां यशः कर्दमेन प्रजाभूता मजि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिद्धानि चिक्लीतवस मे गृहे नितदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीमनपगामिनी यस्यामरण्यं प्रभूतं गावो दास्योश्वानो विन्देयं पुरुषानः महादेव्यै च विद्महे विष्णु पत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् आवहन्ते वितन्वाना कुर्वाना चेरमात्मनः वासागुंसिं मगावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोजने सा स्वाहा श्रेयानुवस्यसो सा स्वाहा तन्त्वाभगप्रविशा स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाके निबगाहं त्रिन्भुजे स्वाहा यदा पप्रवतायन्ति यदा मासहर्जरम् एवं मां ब्रह्मचारिणः धातारायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाबाहि प्रमापद्यस्व नमः बलविकरणाय नमः धवलाक्षतान् समर्पयामि बलविकरणाय नमः बिल्वदलसहित पुष्पं समर्पयामि त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियादिशं जन्मपापसंहारम् एकबिल्वं शिवार्पणं नागहारेण भूषितं नागकुण्डलसंयुक्तम् एकबिल्वं शिवार्पणम् अक्षमालादनं रुद्रं पार्वतीप्रियवल्लभं चन्द्रशेखरमीशानं बिल्वदलं शिवार्पणं सर्वत्रैलोक्यपितरं सर्वत्रैलोक्यमातरं सर्वत्रैलोक्यहर्तारम् एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा अर्पणम् एकबिल्वं शिवार्पणं तुलसी बिल्वनिर्गुण्डि गण्डीरामलकदेवाय नमः ईशानाय देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महतो देवाय नमः भवस्य देवस्य पत्न्यै नमः शर्वस्य देवस्य पत्न्यै नमः ईशानस्य देवस्य महतो देवस्य पत्न्यै नमः निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवले नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः महेश्वराय नमः शम्भवे नमः शशिशेखराय नमः वामदेवाय नमः विरूपाक्षाय नमः कपर्दिने नमः नीललोहिताय नमः शङ्कराय नमः अम्बिकानाथाय नमः शर्वाय नमः लोकेशाय नमः शिवाप्रियाय नमः गंगाधराय नमः ललाटाक्षाय नमः कालकालाय नमः कृपान्धरे नमः भीमाय नमः परश्वस्ताय नमः भगवान्यै नमः जटाधराय नमः प्रियाय नमः प्रियमूर्तये नमः सर्वज्ञाय नमः यज्ञमयाय नमः पंचवक्त्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः कालहस्तीश्वराय नमः अखिलाण्डेश्वरी समेत नमः कामाक्षीदेवताय नमः गुरुचन्द्रशेखर पादुकाभ्यां नमः देवादिनः शंकर जयेन्द्र विजयेन्द्र पादुका
देवताभ्यां नमः भारती सीताजनवग्रहेन्द्रादि अष्टदिक्पालकैमचित्रगुप्त सूर्यनारायण स्वामिने नमः अभिदकुतलाम्बिका अरुणाचलेश्वराय नमः कामाक्षी